भगवते वासुदेवाय। श्रीशुक उवाच तेऽन्योन्यतोऽसुराः पात्रं हरन्तस्त्यक्तसौहृदाः क्षिपन्तो दस्युधर्माण आयान्तीन्ददृशुस्त्रिजम् अहो रूपमहो धाम अहो अस्यानवं वयः इति ते तामभिद्रुत्य पप्रच्छुर्जातहृच्छयाः का त्वं कञ्जबलासाक्षि कुतो वा किञ्चिकीर्षसि कस्यासि वद वामोरुमथ्नन्तीव मनांसिनः न वयं त्वामरैर्दैत्यैः सिद्धगन्धर्वचारणैः नास्पृष्टपूर्वाञ्जानीमो लोकेशैश्च कुतो नृभिः नूनं त्वं विधिना शुभ्रूः प्रेषितासि शरीरिणां सर्वेन्द्रियमनः प्रीतिं विधातुं सघृणेन किम् सा त्वन्न स्पर्धमानानामेकवस्तुनि मानिनी ज्ञातीनां बद्धवैराणां संविधत्स्वसु मध्यमे वयं कश्यपदायादा भ्रातरः कृतपौरुषाः विभजस्व यथा न्यायन्नैव भेदो यथा भवेत् इत्युपमन्त्रितो दैत्यैर्मायायोषिर्वपुर्हरिः प्रहस्य रुचिरापाङ्गैर्निरीक्षन्निदमब्रवीत्। श्रीभगवानुवाच कथं कश्यपदायादाः पुंश्चल्यां मयि सङ्गताः विश्वासं पण्डितो जातु कामिनीषु न यातिः सालावृकाणां स्त्रीणां च स्वैरिणीनां सुरद्विषः सख्यान्याहुरनित्यानि नूत्नं नूत्नं विचिन्वता। श्रीशुक उवाच इति ते क्ष्वेलितैस्तस्या आश्वस्तमनसोऽसुराः जहसुर्भावगम्भीरं ददुश्चामृतभाजनम् ततो गृहीत्वामृतभाजनं हरिर्बभाष ईषत्स्मितशोभया गिरा यद्यभ्युपेतं क्वच साध्वसाधु वा कृतं मया वो विभजे सुधामिमाम् इत्यभिव्याहृतं तस्या आकर्ण्यासुरपुङ्गवाः अप्रमाणविदस्तस्यास्तत्तथेत्यन्वमं सदा अथोपोष्य कृतस्नाना हुत्वा च हविषानलं दत्त्वा गोविप्रभूतेभ्यः कृतस्वस्त्ययनाद्विजैः यथोपजोषं वासांसि परिधायाहतानि ते कुशेषु प्राविशन् सर्वे प्रागग्रेष्वभिभूषिताः प्राङ्मुखेषूपविष्टेषु सुरेषु दितिजेषु च धूपामोदितशालायाञ्जुष्टायां माल्यदीपकैः तस्यान्नरेन्द्रकरभोरुरुषद्दुकूलश्रोणीतटालसगतिर्मदविह्वलाक्षी सः कूजति कनकनूपुरसिञ्जितेन कुम्भस्तनीकलशपाणिरथाविवेश ताहं श्रीसखीं कनककुण्डलचारुकर्णनासाकपोलवदनां परदेवताख्यां संवीक्ष्य सम्मुमुहुरुस्मितवीक्षणेन देवासुरा विगलितस्तनपट्टिकान्ताम् असुराणां सुधादानं सर्पाणामिव दुर्नयं मत्वा जातिनृशंसानान्नतां व्यभजदच्युतः कल्पयित्वा पृथक् पङ्क्तिरुभयेषां जगत्पतिः तांश्चोपवेशयामास स्वेषु स्वेषु च पङ्क्तिषु दैत्यान् गृहीतकलशो वञ्चयन्नुपसञ्चरैः दूरस्थान् पाययामास जरामृत्युहरां सुधां ते पालयन्तः समयमसुराः स्वकृतं नृप तूष्णीमासन् कृतस्नेहा स्त्रीविवादजुगुप्सया
तस्यां कृतातिप्रणयाः प्रणयापायकातराः बहुमानेन चाबद्धानोचुः किञ्चन विप्रियम् देवलिङ्गप्रतिच्छन्नः स्वर्भानुर्देव संसदि प्रविष्टः सोममपि वच्चन्द्रार्काभ्यां च सूचितः चक्रेण क्षुरधारेण जहारपि बतः शिरः हरिस्तस्य कबन्धस्तु सुधया प्लावितोपतत् शिरस्त्वमरतान्नीतमजोग्रहमचीक्लपत् यस्तु पर्वणि चन्द्रार्कावभिधावति वैरधीः पीतप्राये मृते देवैर्भगवान् लोकभावनः पश्यतामसुरेन्द्राणां स्वं रूपं जगृहे हरिः एवं सुरासुरगणाः समदेशकालहेत्वर्थकर्ममतयोऽपि फले विकल्पाः तत्रामृतं सुरगणाः फलमञ्जसा पुर्यत्पादपङ्कजरजश्रयणान्न दैत्याः यद्युज्यते सुवसुकर्म मनोवचोभिर्देहात्मजादिषु नृभिस्तदसत्पृथक्त्वात् तैरेव सद्भवति यत्क्रियते पृथक्त्वात् सर्वस्य तद्भवति मूलनिषेचनं यत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे मृतमथने नवमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।